श्रीः श्रीमते रामानुजाय नमग श्रीमते निगमान्तमघादेशिकाय नमः श्री इन्द्राक्षी स्तोत्रम् अस्य श्री इन्द्राक्षी स्तोत्र महामन्त्रस्य ससीपुरन्दर शशिपुरन्दरऋषिः अनुष्टुब्चन्दः इन्द्राक्षी दुर्गा देवता लक्ष्मीर्बीजं भुवनेश्वरी शक्तिः भवानी कीलगम् मम इन्द्राक्षी प्रसाद सिद्ध्यते जबे विनियोगा लवन्त श्लोका शिवा भवानी रुद्राणी शङ्करा दशरीरिणी ऐरावद गजारूपा वज्रहस्ता वरप्रदा दूज्जटीविकटीकोरी यष्टाङ्गीनरभोजिनी प्रामरीकाञ्जी कामाक्षी क्वनन्माणिक्यनूपुरा ह्रीङ्कारी रौद्रवेदाली हृङ्कार्यमृदपाणिनी त्रिभास्मप्रहरणा त्रिशिरा रक्तलोचना नित्यासकलकल्याणी सर्वैश्वर्यप्रदायिनी दाक्षायिनी बद्मगस्ता भारती सर्वमङ्गला कल्याणी जननी दुर्गा सर्वदुःखविनाशिनी इन्द्राक्षी सर्वभूदेसी सर्वरूपा मणोन्मणि महिषमस्तकनृत्यविनोदन स्फुटरणन्मणिनोपुरपादुका जननरक्षन मोक्षविदायिनी जयतु सुम्बनिसुम्ब निषूदिनी शिवा च शिवरूपा च शिवशक्तिपरायणि मृत्युञ्जयी महामायी सर्ववारिणी ऐन्द्रीदेवी सदा कालं शान्तिमासु करोतु मे ईश्वराताङ्गनिलया इन्दुबिम्बनिबालना सर्वगप्रशमनि सर्वमृत्युनिवारिणि अबवर्गप्रदारम्या आयुरारोग्यदायिनि इन्द्रादिदेवसंस्तुत्या हि गामुत्रबलप्रदा हि चा च इब भस्मायुधाय विद्महे रक्तनेत्राय धीमहि धनो ज्वरहर प्रचोदयात् मन्त्रः ॐ ऐं ह्रीं श्रीं क्लीं क्लूं इन्द्राक्षै नमः ॐ नमो भगवती इन्द्राक्षी सर्वजनसम्मोगिनी कालरात्रि नारसिंही सर्वसत् ृसंहारिणि अनले अभये अजिते अबराजिते मघासिंहवाहिनि महिषासुरमद्दिनि घन घन मद्दय मदय मारय मारय सोषय सोषय दाहय दाहय मगाग्रहान् संहर संहर यक्षग्रह राक्षस्रह स्कंद ग्रह विनायक ग्रह बाल ग्रह कुम ग्रह, ग्रह, ग्रह चोरग्रगोध्रगभेद्रग मद्दय मद्दय मद्धय मद्धय निग्रहनिग्रह तूमबोधान् सन्त्रा वय सन्त्रामय उष्णज्वर पित्तज्वर साधज्वर श्लेष्मज्वर श्लेष्मज्वरकवज्वर आलाबज्वर सन्निबादज्वर मगेंद्रजर कृत्रिमज्वर कृत्यार हे हा एक हिखर तैयाक ज्वर त्रैया क्वर चतुर्कजर पंचाघिक बक्षज्वर मासज्वर षण्मा सम सर ज्वरा सरज्वर ज्वराला सर वज ज्वरा नाशय नाशय हर हरे घन घन दग दग भज भज दाड़य दाड़य आकर्षय आकर्षय विद्वेशय विद्वेशय स्तंभ स्तम्भय मोघय मोघय उच्चाडय उच्चाडय ॐ वट् स्वाहा ॐ ह्रीं ॐ नमो भगवति त्रैलोक्यलक्ष्मी सर्वजनवशङ्करी सर्वदुष्टग्रह स्तम्भिङ्गाली काम रूपिणि कालरूपिणि घोररूपिणि परमन्त्र परयन्त्र प्रभेदिनि प्रदिपडमित्वंसिनि प्रबलदुरकविमर्दिनि शत्रुकरच्छेदिनी शत्रुमां शत्रु सभक्षिणि सकलदुष्टज्वरनिवारिणि भूदप्रेदपिसा ब्रह्मराक्षसयक्ष यमदूतसाकिनी भागिनि कामिनि स्तम्भि मोगिनि वशङ्करि गुक्षिरोगशिरोगनेत्ररोगक्षया बस्मारकृष् आदिमहारोगनिव <Sess> ऋणी मम सर्वरोगं नाचय नाचय ह्रां त्रीं ह्रीं ह्रूं ह्रैं ह्रों ह्रहा हों बट् स्वाहा ॐ नमो भगवती मागेश्वरी मघाचिन्तामणि दुर्गे सकलसिद्धेश्वरि सकलजनमनोहारिणि कालकालरात्रि मघाघोररूपे प्रदिघद विश्वरूपिणि मधुसूदनि महाविष्णुस्वरूपिणी शिरशूलकटिशूल अङ्गशूल पार्श्वशूलनेत्रशूल कर्णशूलभक्षशूल पाण्डुरोग कामारादीन् संहर संहर नाचय नाचय वैष्णवी ब्रह्मास्त्रेण विष्णुचक्रेण रुद्रशूलेन यमदण्डेन वरुणपासेन वासवज्रेण सर्वानगरीं पञ्जय पञ्जय राजयक्ष्मक्षय रोग ताबज्वर निवारिणि मम सर्वज्वरं नाचय नाचय यरलवस सः सर्वग्रहान् ताभय ताभय संहर संहर चेदय चेदय उच्चाडय उच्चाडय ह्रां ह्रीं ह्रूं बट् स्वाहा उत्तरन्यासः करण्यासः इन्द्राक्षे अङ्गुष्ठाभ्यां नमः मगालक्ष्मी दज्जनेभ्यां नमः महैश्वर्ये मध्यमाभ्यां नमः अम्बुजाक्षै अनामिकाभ्यां नमः गात्यायन्यै कनिष्ठिकाभ्यां नमः कुमार्यै करदलकरपृष्ठाभ्यां नमः अङ्गन्यासः इन्द्राक्षी हृदयाय नमः महालक्ष्म्यै शिरसि स्वाहा महेश्वर्यै शिकायै वषट् अम्बुजाक्षै कवचाय होम गात्यायन्यै नेत्रत्रयाय वौषट् कोमायै अस्त्राय भूर्भुवत्सु समर्पणम् गुह्यादिगुह्य गोत्रीत्वं गृहाणास्मत्कृतं जं सिद्धिर्भवतु मे देवी त्वत्प्रसादान् मयि स्थिरान् बलच्रुधिः नारायण उवाच ै नाम सदै दिव्यैः स्तुताचक्रेणधीमदा आयुरारोग्यमैश्वर्यम् अभमृत्योभयाबहम् चयामस्मारगोष्टादि ताब्वरनिवारणम् चोरव्याघ्रभयं तत्र सीदज्ज्वरनिवारणं महेश्वरमहामारी सर्वज्वरनिवारणं सीदबैतकवादादि सर्वरोगनिवारणं सन्निज्वरनिवारणम् सर्वज्वरनिवारणं सर्वरोगनिवारणं सर्वमङ्गलवर्धनम् सदमावर्धयेत्यस्तु मुज्यते व्यादिबन्धनात् आवर्धयन् सहस्रात्तु लभदेवाञ्जितं बलं एदोस्त्रं महापुण्यं च पेदायुष्यवर्धनं विनाचाय च रोगाणाम् अमृत्योहराय च द्विजैनित्यमिदं जप्यं भाग्यारोग्याभि सुभिः नाभिमात्रजले स्थित्वा सहस्रपरिसङ्क्यया जेत् स्तोत्रमिमं मन्त्रं वाचां सिद्धिर्भवेत्तदघा अनेन विधिना भक्त्या मन्त्रसिद्धिश्च जायते सन्तुष्टा च भवेद्देवी देवी प्रत्यक्षा सम्प्रजायते सायं सदं पणेनित्यं षण्मासासिद्धिरुच्यते सौरव्यादिभयस्थाने मनसा यनुचिन्तयन् सम्बत् सर्वकामात्य सर्वकामात्रसिद्धये राजानं मह्यमाप्नोति षण्मासान्नात्र संसयगा अष्टो दोर्विः समायुक्ते नानायुधविसारते भूदप्रेदपिसाचेभ्यो रोकारादिमुगैरभि नागेभ्य विषयन्त्रेभ्यः आविचारैर्महेश्वरी रक्ष मां रक्षमां नित्यं प्रत्यहं भोजितमया सर्वमङ्गलमाङ्गल्ये शिवे सर्वात्त शरण्ये शरण्येत्रियं भगे देवि नारायणि नमोऽस्तु ते प्रदात्महेन्द्राय देवराज्यं च शाश्वतम् इन्द्रस्तोत्रमिदं पुण्यम् महदैश्वर्यकारणम् इति इन्द्राक्षीस्तोत्रं समाप्तम् अडियेन् रामानुजदासन् लोका समस्ता सुखिनो भवन्तु सर्वे जनाः सुखिनो भवन्तु जय जय देवी दुर्गा दुर्गादेवी चरणम् देवी चरणम्